नमस्काराः सुहृदः सर्वेषां श्रोतॄणां स्वागतम् अस्ति। अद्य सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणपाठे 52-द्विशततमः पाठः प्रारभ्यते। विगते पाठे श्रापाके द्राकुत्सायां गतौ उषाभक्षणे रादाने ला आदाने एतेषां पञ्चानामपि धातूनां सर्वेषु लकारेषु रूपाणि निगदितानि। ततः अग्रे अद्य दाप् लवने इत्यारभ्य रूपाणि उच्यन्ते। दाप् धातुः वर्तते लवने अर्थे। लवनं लूय् छेदने छेदनं कर्तनं। छेदने अर्थे अयं दाप् धातुः वर्तते। अस्य घुसंज्ञा नास्ति। दाधा घ्वदाप् अदाप् दाप् दैपौ विना। दाप् धातोः दैप धातोश्च तस्यापि दैपः अपि ऐकारस्य आत्वे दाप् इति रूपं जायते। पकारे सत्येव ऐकारस्य आत्वं भवति। नानुबन्धकृतमनेजन्तत्वम् इति परिभाषया अनुबन्धनिमित्तकम् अनेजन्तत्वम् एजन्त भिन्नत्वं न भवति। अतः पकारे अनुबन्धे सत्यपि दैप धातुः एजन्त एव उच्यते। तस्मात् तस्य ऐकारस्य आत्वे तस्यापि दाप् इति रूपं भवति। अतः दाधा घ्वदाप् इति सूत्रे अदाप् शब्देन दापः अपि दैपः अपि उभयोरपि धात्वोः घुसंज्ञायाः निषेधो वर्तते। घुसंज्ञा नास्ति। यदि घुसंज्ञा स्यात् तदा किं भवेत्? एर्लिङि। एर्लिङि इत्यत्र घूमास्था गापा जहातिशाम् इति पदस्य अनुवृत्तिरस्ति। घुसंज्ञकादीनां धातूनां किं भवति? एर्लिङि इति सूत्रेण आशीर्लिङि आकारस्य एकारो भवति। स एकारादेशः स्यात्। यदि घुसंज्ञा स्यात् तर्हि अस्य घुसंज्ञा नास्ति, अतः एत्वं न भवति। तथैव लुङि लकारे यदि घुसंज्ञा स्यात् तर्हि गातिस्था घूपा भूभ्यः सिचः परस्मैपदेषु इति सूत्रेण घुसंज्ञकात् धातोः परस्य सिचो लुक् भवति। स लुक् स्यात्, परन्तु घुसंज्ञायाः अभावे लुगपि न भवति। अपि तु यथा अन्येषाम् आकारान्तानां धातूनां रूपाणि उक्तानि धातोः सगागमे यमरं नमातां सक्च सिचश्च इडागमे, तथैव अस्यापि धातोः दा धातुवत् रा धातुवत् ला धातुवत् रूपाणि भविष्यन्ति। किंच घुसंज्ञायाः अभावेन नेर्नकारस्य णत्वं नित्यं न भवति। नेर्गद नद पत पद घूमास्यति हन्ति याति वाति द्राति प्साति वपति वहति शाम्यति चिनोति देग्धिषु च इति सूत्रेण घौ घुसंज्ञके धातौ परतः उपसर्गस्थात् निमित्तात् परस्य नेर्नस्य णत्वं भवति। यदि घुसंज्ञा स्यात् तदा नेर्नस्य नित्यमणत्वं स्यात्, किन्तु अस्य दापः घुसंज्ञा नास्ति। अतः निर्गद इति सूत्रम् अत्र न प्रवर्तते। तर्हि किं भवति? णत्वं नेर्नकारस्य विकल्पे न भवति। विकल्प विधानार्थं सूत्रमस्ति
शेषे विभाषा कखादा वशांत उपदेशे। अकखादौ अशांते शेषे विभाषा, शेषे गदनदादि भिन्ने, अकखादौ ककारादि खकारादि भिन्ने, अशांते शकारांत भिन्ने धातौ परतः निर्नकार सिणत्वं विकल्पेन भवति। सविकल्पः अत्र प्रवर्तते। अतः रूपद्वयं प्रदर्शितं प्रणिदाति प्रणिदाति, अणत्व पक्षे प्रणिदाति, अणत्वाभाव पक्षे प्रणिदाति भवतु। इदानीं रूपाणि वक्तव्यानि। लटि दाति दातः दान्ति, दासि दाथः दाथ, दामि दावः दामः। लिटि ददौ ददतुः ददुः, ददिथ ददाथ ददथुः दद, ददौ ददिव ददिम। लुटि दाता दातारौ दातारः, दातासि दातास्थः दातास्थ, दातास्मि दातास्वः दातास्मः। लिटि दास्यति दास्यतः दास्यन्ति, दास्यसि दास्यथः दास्यथ, दास्यामि दास्यावः दास्यामः। लोटि दातु दातात् दातां दान्तु, दाहि दातात् दातं दात, दानि दाव दाम। लङि अदात् अदाताम् अदुः अदान्, अदाः अदातम् अदात, अदाम अदाव अदाम। विधिलिंगी दायात् दायाताम दायुः, दायाः दायास्तम दायास्त, दायात् दायात् दायाताम दायुः, दायाः दायातम दायात, दायाम दायाव दायाम। आशीर्लिंगी दायात् दायास्ताम दायासुः, दायाः दायास्तम दायास्त, दायासम दायास्व दायास्म। दायास्ताम इति रूपम लिखितं ग्रंथे। किं दर्शयितुं? दापः भूसंज्ञायाः अभावात् आशीर्लिंगी एत्वं न भवति इति दर्शयितुम्। एवमेव अग्रे अदासीत् इति रूपं लिखितं। लुङ् लकारे सिचः लुक् न भवति भूसंज्ञायाः अभावात्। अतः लुङि रूपाणि भवन्ति अदासीत् अदाशिष्टाम् अदाशिषुः, अदासीः अदाशिष्टम् अदाशिष्ट, अदाशिषम् अदाशिष्व अदाशिष्म। लृङि अदास्यत् अदास्यताम् अदास्यन्, अदास्यः अदास्यतम् अदास्यत, अदास्यम् अदास्याव अदास्याम। दापलवने इति धातोः सर्वेषु लकारेषु रूपाणि उक्तानि। अग्रे धातुः अस्ति ख्या प्रकथने। ख्या धातुः प्रकथने अर्थे वर्तते। आख्याहि मे को भवानुग्रह रूपो, आख्याहि। ख्या धातोः लोटी लकारे मध्यम पुरुषैक वचने रूपम, आंग इति उपसर्गः, आख्याहि। अयं सार्वधातुक मात्र विषयः। अस्य धातोः प्रयोगः केवलं सार्वधातुकेषु चतुर्षु लकारेषु भवति। लटि लोटि लङि विधिलिङि च। षट्सु आर्धातुक लकारेषु अस्य प्रयोगो नास्ति। अन्ये च ये आर्धातुक प्रत्ययाः तेष्वपि नास्ति। कृत्स्वपि आर्धातुक प्रत्ययेषु अस्य प्रयोगो नास्ति। तत्र किं मानं? ख्या प्रकथने इति धातोः प्रयोगः केवलं सार्वधातुकेषु भवति, आर्धातुकेषु प्रत्ययेषु न भवति। इत्यत्र मानं किम्? अस्ति किमपि प्रमाणं? तर्हि उपस्थापनीयं। प्रमाणम् उपस्थाप्यते। सस्थानत्वं नमः ख्यात्रे इति वार्तिकं
तद भाष्यम चेह लिंगम इह अस्मिन् अर्थे अस्य धातोः प्रयोगः सर्वधातुकेषु एव अस्ति आर्धातुक प्रत्ययेषु नास्ति इत्यत्र लिंगम ज्ञापकम प्रमाणम अस्ति किम सस्थानत्वं नमः ख्यात्रे इति वार्तिकम वार्तिकम अस्ति किमस्ति वार्तिकम सस्थानत्वं नमः ख्यात्रे इदं वार्तिकम अत्र प्रमाणं कथम इदं वार्तिकं कथं प्रमाणं वार्तिकस्य अर्थः कः अर्थविधानाय उच्यते सस्थानो जिह्वा मूलीयः स न इति ख्यायादेशस्य खशादित्वे प्रयोजनम इत्यर्थः वार्तिकस्य कः अर्थः सस्थानः अर्थात जिह्वा मूलीय सस्थानस्य भावः सस्थानत्वम् अर्थात जिह्वा मूलीयः आदेशः सस्थान शब्दवाच्यः आदेशः कः आदेशः जिह्वा मूलीयः जिह्वा मूलीयः आदेशो भवति कुपवः कः पौच इति सूत्रेण कवर्गे परे जिह्वा मूलीयः अपवर्गे परे उपधमानीय आदेशो भवति विसर्गस्य स्थाने नमः ख्यात्रे इति वाक्यमस्ति ख्या धातोः त्रिचि प्रत्यये ख्यात्रि इति प्रातिपदिकं तस्य नमः पदयोगे चतुर्थ्याम एकवचने रूपम ख्यात्रे नमः इति अव्ययं वर्तते नमः ख्यात्रे नमः इत्यत्र यः विसर्गः तस्य विसर्गस्य स्थाने जिह्वा मूलीयः आदेशः प्राप्तः परः कः अस्ति खकारः खकारे परे कुपवोः कः पौच इति सूत्रेण नमः इति विसर्गस्य यः जिह्वा मूलीयः आदेशः प्राप्तः अस्ति स जिह्वा मूलीयादेशो न भवति अत्र न इति पदम अध्याहृत्य अर्थः क्रियते वार्तिके न इति शब्दः अध्याहरणीयः नमः ख्यात्रे इत्यत्र विसर्गस्य स्थाने सस्थानत्वम् अर्थात जिह्वा मूलीयादेशो न भवति इति वार्तिकं वर्तते वार्तिकस्य अर्थः अवगतः अर्थे अवगतेपि कथमिदं वार्तिकं प्रमाणं जातं ख्या प्रकथने इति धातोः प्रयोगः सार्वधातुकेषु एव भवति आर्धातुकेषु न भवति इत्यत्र प्रमाणं कथं जातं महाभूत नमः ख्यात्रे इत्यत्र विसर्गस्य स्थाने जिह्वा मूलीयो महाभूत तदापि इदं वार्तिकं कथं प्रमाणम् अतएव उच्यते तद भाष्यं च इह लिंगम एतद् वार्तिकस्थं यद् भाष्यं तदपि प्रमाणं कथं तख्यायादेशस्य खशादित्वे प्रयोजनम् चक्षिणा ख्याय इति सूत्रं पठितं चक्षिंग धातोः स्थाने ख्याय आदेशो भवति तत्र भाष्यकृता किम् उक्तं ख्यायः स्थाने खशायादेशो विधातव्यः पठितम् अस्माभिः ख्याय इति आदेशो न भवति अपितु ख्यायः स्थाने खशाय इति आदेशो भवति कस्य स्थाने चक्षिणः धातोः स्थाने स्थानी चक्षिंग धातु तस्य स्थाने ख्यायादेशं बाधित्वा खशायादेशो भवति यदि खशायादेशो भवति तदा चक्ष्यौ चक्ष्ये इति रूपं कथं सिद्ध्यति तत्र उक्तं
क्षायः शस्य यो वा, यह क्षाय आदेशः तस्य यह शकारः तस्य शकारस्य स्थाने विकल्पेन यकारः आदेशो भवति। शकारस्य स्थाने यकारः आदेशो भवति। यकारादेशे कृते किं रूपं जातं? ख्याय। इदानीं किं प्रयोजनं? ख्याय इति तु सूत्रकृता आदेशः कथितः एव, तस्य आदेशस्य स्थाने क्षाय आदेशे क्रियते, तत्र शकारस्य पुनः यकारादेशः क्रियते। अस्य क्षायादेश विधानस्य तस्य स्थाने यकारादेश विधानस्य च प्रयोजनं किम्? तदेव प्रयोजनं कथितं नमः ख्यात्रे। प्रयोजनम् इदम् अस्ति। नमः ख्यात्रे इत्यत्र विसर्गस्य जिह्वा मूल्यो न भवति अनया प्रक्रियया। अया प्रक्रियया चक्षिणः स्थाने क्षाय आदेशः, क्षायः शस्य स्थाने यकारादेशः। अनया प्रक्रियया नमः ख्यात्रे इत्यत्र विसर्गस्य जिह्वा मूल्यो न भवति। कथं न भवति? योऽयं शकारस्य स्थाने यकारादेशः कृतः सः पूर्वत्रा सिद्धीय काण्डे पठितः, पूर्वत्रा सिद्धम् इत्यधिकारे पठितः। तेन पूर्वत्रा सिद्धीयतया अयं यकारादेशः असिद्धो भवति। शपाद सप्ताध्यायीं प्रति त्रिपादी असिद्धा, अत्रिपाद्याम् अपि पूर्वं प्रति परं शास्त्रम् असिद्धम्। इदं परं शास्त्रं शस्य यो वा इति असिद्धं भवति। किं प्रति? शर्परे विसर्जनीयः इति सूत्रं प्रति। सूत्रमस्ति, सूत्रमस्ति। किं सूत्रमस्ति? विसर्जनीयः। शर्परे खरि परतः विसर्गस्य विसर्ग एव भवति, नान्यत्। विसर्गस्य स्थाने यत् सत्वं प्राप्तं तन्न भवति। विसर्गस्य स्थाने यः जिह्वामूलीयः आदेशः प्राप्तः सोऽपि न भवति। उदाहरणं किमस्ति? शर्परे विसर्जनीयः इति सूत्रस्य उदाहरणं किमस्ति? कः? सरुः। तकारः वर्तते खर्, तस्मात् परः शर अस्ति सकारः। तो शर्परे खरि परतः कः इत्यत्र यः विसर्गः तस्य विसर्ग एव भवति। विसर्जनीयस्य सः इति सत्वं न भवति। कः? सरुः इत्येव रूपम्। एवं घनाघनः क्षोभणः, क्षोभणः इत्यत्र क्ष इत्यत्र ककारात् परः षकारः, खर अस्ति ककारः, तस्मात् परः शर अस्ति षकारः। अतः शर परकः खर अस्ति, तस्मिन् खरि परे विसर्गस्य विसर्ग एव भवति। यः अन्यः प्राप्तः जिह्वामूलीयः सः न भवति। तो यथा घनाघनः क्षोभणः इत्यत्र क्षोभणः इति शब्दे परे घनाघनः इति विसर्गस्य जिह्वामूल्यो न भवति, अपितु विसर्ग एव तिष्ठति। तथैव अत्रापि कुत्र? नमः ख्यात्रे इत्यत्रापि शर्परे विसर्जनीयः इति सूत्रेण विसर्गस्य स्थाने विसर्ग एव भवति। नमः ख्यात्रे इत्यत्र किं भवति? शर्परे विसर्जनीयः इति सूत्रेण विसर्गस्य स्थाने विसर्ग एव भवति। कथं? खर अस्ति, ख्यात्रे इत्यत्र खकारः, तस्मात् परः शर क्वास्ति? शर अस्ति यत्वस्य असिद्धतया षकारः। क्षायादेशे प्रयोजनम् उच्यते। यदा क्षायादेश क्रियते तस्य षकारस्य यकारादेशः क्रियते, स च यकारादेशः असिद्धकाण्डे पठ्यते।
तदा किं भवति? शर्परे विसर्जनीयः इति सूत्रदृष्टौ शस्ययो वा इति यकारादेशः असिद्धो भवति। यकारादेशस्य असिद्धतया ख्यात्रे इत्यत्र खकारात् परः कः वर्णः अस्ति? षकारः, न तु यकारः। खकारात् परः षकारः अस्ति। अतः शर पर के खरि परे सर परे विसर्जनीयः इति सूत्रं प्रवर्तते। तेन सूत्रेण विसर्ग एव भवति, जिह्वामूलीयो न भवति। इदं प्रयोजनं कस्य? कृष्णायादेशस्य। तेन एतत् प्रयोजन कथनेन इदं सिद्ध्यति यत् अयं ख्या धातुः सार्वधातुके एव प्रयुज्यते, न तु आर्धधातुके प्रत्यये। कथम? यदि अयं धातुः आर्धधातुके प्रत्यये प्रयुज्येत तदा अस्मात् धातोः त्रिचि प्रत्यये ख्या प्रकथने इति धातोः त्रिचि प्रत्यये ख्यात्रिशब्दात् चतुर्थे वचने ख्यात्रे नमः। नमः ख्यात्रे इत्यत्र अत्र तु सर पर कः खकारः नास्ति। अत्र यः ख्या अस्ति खकारात् परः यकारः, स तु औपदेशिका एव अस्ति। पूर्वत्र सिद्धीय काण्डे पठितः आदेशस्तु नास्ति येन असिद्धः स्यात्। अत्र तु भवेदेव जिह्वामूलीयः आदेशः नमः ख्यात्रे इति वाक्ये भवेदेव। यदि ख्या प्रकथने इति धातुः आर्धधातुके प्रयुज्येत तदा तेन किं सिद्धम्? अयं ख्या प्रकथने इति धातुः आर्धधातुके प्रत्यये न प्रयुज्यते। अस्मात् धातोः आर्धधातुकसंज्ञकः प्रत्ययः न जायते, न उत्पद्यते। यदा अस्य धातोः प्रयोगो नास्ति तत्र तदा ख्यात्रे इत्यत्र कः धातुः? चक्षिङ् धातुः। तस्य स्थाने कः आदेशः? खशाय आदेशः। तस्य षकारस्य शशयो वा इति यत्वं स च यकारादेशः शर्परे विसर्जनीयः इति सूत्रदृष्ट्या पूर्वत्र सिद्धम् इत्यनेन असिद्धः। यत्वस्य असिद्धतया तत्र शर्परे विसर्जनीयः इति सूत्रदृष्टौ खकारात् परः षकारः अस्ति। खकारः खर्, तस्मात् परः षकारः शर्। अतः शर परे खरि परतः शर परे विसर्जनीयः इति सूत्रं प्रवर्तते। तेन सूत्रेण विसर्ग एव भवति, तस्य स्थाने जिह्वामूलीयादेशो न भवति। एवं प्रकारेण सिद्धमिदं यत् अस्य धातोः प्रयोगः केवलं सार्वधातुकेषु भवति, नार्धधातुकेषु इति स्पष्टीकृतम्। सस्थानो जिह्वामूलीयः स न इति वार्तिकस्य अर्थः कृतः। सस्थानत्वं नमः ख्यात्रे इति वार्तिकस्य अर्थः। नमः ख्यात्रे इति वाक्ये नमः इति विसर्गस्य जिह्वामूलीयादेशो न भवति। इदं वार्तिकं किञ्च ख्यायादेशस्य खशादित्वे चक्षिणः ख्याय इति यः सूत्रकारेण ख्याय आदेशः कृतः, तस्य ख्यायः स्थाने यः भाष्यकारेण खशाय आदेशः कृतः, तस्य खशायः यः यकारादेशः कृतः, स च यकारादेशः पूर्वत्र सिद्धीय काण्डे पठितः। तेन इदं सिद्धं भवति यत् नमः ख्यात्रे इत्यत्र यः ख्यात्रे इति पदे ख्या धातुः अस्ति, स ख्या धातुः अयं नास्ति। यतो हि अस्य प्रयोगः आर्धधातुके न भवति। यदि स्यात् तदा तु तत्र जिह्वामूलीयः भवेदेव, किन्तु सूत्रकारैः भाष्यकारैः च उच्यते यत् अत्र जिह्वामूलीयो न भवति। तेन इदं सिद्धं यत् अस्य धातोः प्रयोगः आर्धधातुके नास्ति, केवलं सार्वधातुके एव अस्ति इति। संपूर्वस्य ख्यातेः प्रयोगो न इति न्यासकारः। किञ्च अस्यापि
ख्या धातोः श्रम इति उपसर्गपूर्वकस्य प्रयोगो न भवति इति न्यासकारस्य मतम् अस्ति। इदानीम् अस्य ख्या धातोः सर्वेषु तेषु चतुर्षु लकारेषु रूपाणि वक्तव्यानि। लटि ख्याति ख्यातः ख्यान्ति, ख्यासि ख्यातः ख्यातः, ख्यामि ख्यावः ख्यामः, लोटि ख्यातु ख्यातात् ख्यातां ख्यान्तु, ख्याहि ख्यातात् ख्यातं ख्यातः, ख्यानि ख्यावः ख्यामः। लङि अख्यात अख्याताम अख्युः अख्यान, अख्याः अख्यातम अख्यात, अख्याम अख्याव अख्याम। ख्यायात ख्यायाताम ख्यायुः, ख्यायाः ख्यायातम ख्यायात, ख्यायाम ख्यायाव ख्यायाम। एतानि एव रूपाणि भवन्ति अस्य धातोः। अन्यत्र सर्वत्र चक्षिणः ख्याय इत्यस्य रूपाणि भवन्ति। अत्रैव भवतु पाठविरामः। ओम शांति शांति शांति।